इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका ऋचा झा। आदौ मुख्यवार्ता। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य दृश्य श्रव्य इति परान्तर्जालीय माध्यमेन गुजरातस्य सूरतनगरे जलसञ्चयः जनसहभागिता इत्येतस्य पदक्षेपस्य शुभारम्भः कृतः। केन्द्रेण कथितं यत् नौसेनायाः वायुसेनायाः राष्ट्रियापत् प्रतिकार बलस्य च दलानि आन्ध्रप्रदेश तेलंगाना राज्ययोः च साहाय्योद्धारकार्येभ्यः संलग्नानि सन्ति। अपरत्र केन्द्रीय मंत्री शिवराज सिंह तेलंगाना राज्यस्य खम्मम नगरे जलाप्लावित प्रभावित क्षेत्राणां नभस्थ निरीक्षणं विहितवान्। रूसदेशीयः राष्ट्रपतिः व्लादिमीर पुतिन प्रोक्तवान् यत् भारत ब्राजील चीन देशाः यूक्रेन द्वन्द्वस्य विषये सम्भाव्य शान्तिवार्तासु मध्यस्थरूपेण कार्यं कर्तुं शक्नुवन्ति। भाजपेति दलेन जम्मूकश्मीरस्य विधानसभा निर्वाचनाय निज घोषणापत्रं प्रकाशितम्। अपि च पेरिस नगरे पैरालम्पिक क्रीडासु प्रवीण कुमारः पुरुषाणाम् उच्च कूर्दन स्पर्धायां स्वर्णपदकं प्राप्तवान्। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य दृश्य श्रव्य इति परान्तर्जालीय माध्यमेन गुजरातस्य सूरतनगरे जलसञ्चयः जनसहभागिता इत्येतस्य पदक्षेपस्य शुभारम्भः कृतः। असौ कथितवान् यत् जलसंरक्षणं जीवनस्य प्रश्नो वर्तते, इदं मानवतायाः भविष्यस्य च जीवनमस्ति। प्रधानमन्त्री स्वप्रशासनेन जलजीवनोपक्रमम् अटल भूजल योजनां च समेत्य सतत भविष्यस्य दिशि आरब्धानाम् उपक्रमाणाम् एकां श्रृंखलां प्रकाशितवान्। प्रधानमन्त्रिणा एतदपि कथितं यत् जलाभावस्य निवारणाय नूतनाभिनवानां प्रौद्योगिकीनां स्वीकरणस्य समयागतः। केन्द्रीय जलशक्ति मन्त्री सीआर पाटिलः तथा गुजरातस्य मुख्यमन्त्री भूपेन्द्र पटेलः सूरतनगरे राज्यव्यापी जलसञ्चयः जनसहभागिता इत्येतस्य पदक्षेपस्य शुभारम्भं कृतवन्तौ। अस्य पदक्षेपस्य उद्देश्यं सम्पूर्णेऽपि गुजराते प्रायः 8,024,000 वृष्टिजलसञ्चय संरचनानां निर्माणं वर्तते। केन्द्रीय कृषि मंत्री शिवराज सिंह चौहानः, गृह राज्यमन्त्री बंडी संजय कुमारः च तेलंगानायाः खम्मम जनपदे जलाप्लाव प्रभावितेभ्यः जनेभ्यः सर्वसम्भव साहाय्याय आश्वासनं प्रदत्तवन्तौ। मन्त्रिणौ खम्मम जनपदे जलाप्लाव प्रभावित क्षेत्राणां नभस्थ सर्वेक्षणं कृतवन्तौ। सहैव मन्त्रिणौ कृषिक्षेत्राणां परीक्षणमपि कृतवन्तौ यत्र जलाप्लावेन सस्यानि विनष्टानि। राज्यस्य कृषिमन्त्री टी नागेश्वर रावः तथा राजस्व मन्त्री श्रीनिवास रेड्डी केन्द्रीय मन्त्रिभ्यां सह आस्ताम्। एतन्मध्ये ऋतुविभागस्य अधिकारिभिः केषुचित् जनपदेषु अतिवृष्टिकारणेन नारंगवर्णीय संचेतना प्रसारिता। आगामि 4 दिवसेभ्यः 10 जनपदेभ्यः पीतवर्णीय संचेतना अपि प्रसारिता। केन्द्रीय गृहमन्त्री अमित शाहः जम्मू नगरस्य 2 दिवसीय यात्रा समये जम्मू कश्मीर विधानसभा निर्वाचनमाधृत्य भाजपेति दलस्य घोषणापत्रस्य विमोचनेन सह निर्वाचन प्रचारम् आरब्धवान्। श्री शाहः भाजपा दलस्य घोषणापत्रं प्राकाशयत्, यस्मिन् अस्य प्रदेशस्य दलस्य दूरदृष्टिः लक्ष्यानि च निर्दिष्टानि सन्ति। भाजपा पक्षस्य घोषणापत्रस्य उद्घाटने जनसमूहं सम्बोधयन् अमित शाहः अवदत् यत् स्वातन्त्र्यात् आरभ्य जम्मू कश्मीरम् अस्माकं दलस्य कृते महत्वपूर्णमस्ति, तथा च 70+300 इति अनुच्छेदः अधुना इतिहासस्य भागः एव अस्ति, कदापि पुनः न भविष्यति इति सुदृढीकृतवान्। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति।
विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य नवदिल्ल्यां जापानस्य पूर्व प्रधानमन्त्रिणः शिंजो आबे इत्येतस्य पत्न्या अकी आबे इत्यनया सह मेलनं कृतवान्। सामाजिक सञ्चार पटले एकस्मिन् सन्देशे मन्त्रिणा लिखितं यत् अनेन मेलनेन सह शिंजो आबे इत्येतस्य तथा भारत जापानयोः मैत्रीं प्रति तस्य प्रतिबद्धतायाः स्मृतिः पुनरुद्भूता। असौ अभिव्यक्तवान् यत् शिंजो आबे इत्येतस्य रणनीतिक दृष्टिः सर्वदा भारत जापानयोः मध्ये सम्बन्धेषु निरन्तरं प्रगतये मार्गदर्शकस्य भूमिकां निर्वहति। सूचना प्रसारण प्रौद्योगिकी मन्त्री अश्विनी वैष्णवः टोक्यो नगरे जापानदेशस्य प्राविधिक परिवर्तन मन्त्रिणा तारो कोनो इत्यनेन सह उभयोः देशयोः मध्ये आंकिकीय सम्बन्धान् सुदृढीकर्तुं मेलनं कृतवान्। एतौ नेतारौ भविष्यकालिक प्रौद्योगिकीय प्रगतिं लक्ष्यीकृत्य आंकिकीय भूदृश्ये सहयोगस्य नवान्वेषणस्य च मार्गान् अन्विष्टवन्तौ। श्री वैष्णवः भारत जापान संरचनागत सहभागित्वस्य प्रगतिविषये चर्चां कर्तुं जापान बैंक फॉर इंटरनेशनल कॉर्पोरेशन इत्यस्य प्रबन्धनिदेशकेन अध्यक्षेण च तादाशी मैदा इत्यनेन सह अपि मिलितवान्। वाणिज्योद्योग मन्त्री पीयूष गोयलः प्रतिपादितवान् यत् भारत भूमध्य सागरीय सम्बन्धम् अग्रे नेतुम् अयमेव समयो विद्यते इति। नवदिल्ल्याम् अस्य वर्षस्य भारत भूमध्य सागरीय व्यापार सम्मेलने सम्बोधयन् सः भारत भूमध्य सागरीय राष्ट्रयोः मध्ये व्यापारेभ्यः महत्तर सम्बन्धान् समाह्वयत्। भूमध्य सागरीय देशैः वैश्विक व्यापारस्य कृते प्रदत्तस्य मार्गस्य कृते श्री गोयलः कृतज्ञतामपि प्रकटितवान्। केन्द्रीय मन्त्री अभिव्यक्तवान् यत् भारते पर्यटनस्य बहव्यः अवसराः सन्ति इति। जम्मूकश्मीरे विधानसभा निर्वाचनस्य द्वितीयचरणाय अद्य नामाङ्कनपत्राणां परीक्षणं भवति। द्वितीयचरणाय आहत्य 10,300 प्रत्याशिनः 29,300 नामाङ्कनपत्राणि नामाङ्कितानि। ह्यः नामाङ्कनपत्रप्रपूरणस्य अन्तिमो दिवसः आसीत्। सोमवासरे नामाङ्कनपत्रस्य प्रत्यावर्तनाय अन्तिमः दिवसः वर्तते। अस्य मासस्य 25 दिनाङ्के द्वितीयचरणस्य 6 जनपदानां 26 विधानसभासनानां मतदानं भविष्यति। रूसदेशीयः राष्ट्रपतिः व्लादिमीर पुतिन प्रोक्तवान् यत् भारत ब्राजील चीन देशाः यूक्रेन द्वन्द्वस्य विषये सम्भाव्य शान्तिवार्तासु मध्यस्थरूपेण कार्यं कर्तुं शक्नुवन्ति इति। ईस्टर्न इकोनॉमिक फोरम इत्यस्य पूर्णसम्मेलनम् अभिसम्बोधयन् रूसदेशस्य राष्ट्रपतिः अवदत् यत् भारतस्य ब्राजील देशस्य चीन देशस्य च नेतारः यूक्रेन देशस्य स्थितिं परिहर्तुं योगदानं प्रदातुं च पूर्णनिष्ठापूर्वकं प्रयतन्ते। श्री पुतिनः अग्रे अकथयत् यत् असौ यूक्रेन संघर्षस्य विषये त्रिभिः देशैः सह सततं सम्पर्के अस्ति। हरियाणा विधानसभा निर्वाचनात् प्राक् बजरंग पुनिया, विनेशः फोगाट च अद्य दलस्य महासचिवस्य केसी वेणुगोपालस्य अथ च दीपक बावरिया इत्येतस्य उपस्थितौ कांग्रेस दले सम्मिलितौ जातौ। अस्मिन् अवसरे सुश्री फोगाट उक्तवती यत् असौ कांग्रेस दले सम्मिलिता यतोहि एतत् दलं महिलाभिः साकम् अस्ति, तासां संघर्षावधौ तासां समर्थनं करोति। अथ क्रीडावार्तायां मल्लयुद्ध क्रीडायां ज्योतिः बेरवाल इत्येषा स्पेन देशस्य पोन्टेवेद्रा नगरे आयोजितायां U20 विश्व चैम्पियनशिप इति क्रीडायां महिलानां 76 किलोग्राम मितभारवर्गे फ्री स्टाइल इत्येतस्मिन् वर्गे स्वर्णपदकं प्राप्तवती। ज्योतिः ह्यः अन्तिम स्पर्धायां यूक्रेन देशस्य मारिया ओर्लेविच इत्येतां पराजितवती। एकमपि अंकं प्राप्तुम् अवसरं न दत्त्वा इमाम् उपाधिं प्राप्तवती। अपरत्र अन्तिमं स्थानं प्रति गच्छन्ती ज्योतिः मंगोलियन, चीन, तुर्की प्रतिद्वन्द्विनः पराजितवती। पेरिस नगरे पैरालिम्पिक क्रीडासु प्रवीण कुमारः पुरुषाणाम् उच्चकूर्दन स्पर्धायां स्वर्णपदकं प्राप्तवान् इति वार्ताः।